ओम मनो ज्योतिर्युगणास्य बृहस्पतिर्नमिमन्तानो त्वरिषं जगन्नागं शमिमन्तधातु विश्वे देव सह्यमादयन्तामो हृदयाय नमः। ओम अवोरिणे समिराजनानां प्रतिधेनुर्निवार्यते मुखासं जवाय कवया मुज्जिहान Sarva
Krishna Varuna Saranya Adhyana Maruta Kumsada
भगवानां गोपो देवानां जयतां जुगस्ताता उद्धरिकय भगवन्नायुधानुस्तुतनामापकानां अनागुंसे पुत्रान्वाजिनां वाजिनां विग्रहाणां जयतां जन्तु भोगाः अस्माकमिन्द्रः समृते कुर्वते अस्माकं जायिकवस्था जयन्तो अस्माकं वीरा उत्तरे भवन्तु स्मारुदेवा अवताहवेको अमेकान्तितं प्रगिलो भयन्ते गृहाणाङ्गान् विपेपदे अविपेहिताशोकैरन्धेनामित्रास्तमसा सजन्तां मा अवसृषा परापद सर्वे ब्रह्मसगोंसिते गच्छामि गर्भवृष्वमामेकां कञ्चनोषिका मेलायता नरेन्द्रो वाहाशर्मयक्षतो रामः सन्तो महाभोनान्यदता सखा असौ यासेना मरुतः परेखां भेति न ओजसा स्फुटमानाथाङ्गो हततमसा पुरतेन दधा मे अन्यो अन्यन्यजानन् चक्रवाणाः सम्पदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदिते शर्मयच्छतु स्वाहा शर्मयच्छतो वर्माणि ते वर्मणा छादयामि सोमस्त्वा राजानतेनानुवस्तं मा पुरोर्बलीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तो हरे ओं मा विभ्राट्यतिवतु सौम्यं वायुधरजनपदा भव्योतं मा वातजोतो जो अविरक्षति त्वना प्रजाः उपभोगपुरुधा विराजते उद्यञ्जातवेदसं देवं वहन्ति केतवः दृश्यविश्वाय सूर्यं मा तेनापावगच्छसा पुरण्यं तञ्जना अनोतं वरुणस्य चेतन्यावगतो आगतगुं रथेन सोर्धत्वता मध्वाजनगुं समञ्जाते तं प्रज्ञतायं वेन चित्रं देवानां मास्तं प्रज्ञतायोर्वरा विश्वते मथा ज्येष्ठता किंबरैकलगु सविदं मा प्रवेशेनं प्रजनं गोहसे ध्वनिमाशुं जयन्तमरुया सुवकसे अयं वेन शोदय कृष्णेरायोतजरायोरसोऽभिमाने ममपाकुसङ्गमे सोर्धशशि सुन्न विक्रामते वीर्यन्ते चित्रं देवानां मुदगादनेकां चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षगुंस्तोजात्मा जगतस्तुकसा आनैराभिर्विदधेषु सत्रिविश्वानरः सविता देव एको अपि यथा युवानो मत्सधानो विश्वं जगदभिविद्वे मनेका जगद्यगच्छ वृत्रहन्मुदगा अविशोधा सर्वन्तलिन्द्रदेवसे तारि विश्वदर्शनो ज्योतिकयसि सोऽर्धा विश्वमाभासि रोचनं तसोर्धस्य देव त्वं तन्महिमं मध्याकर्तोर्विगतगो सञ्जभार जले दरिद्रारिकः समस्तादाभ्यात्मे वासकनुते शिवस्वैतं मृतस्य वरुणस्य विचक्षे सूर्यो रूपं कृणुते द्यौरूपम् अनन्तमन्यदुषस्य वाजः कृष्णमन्यधरितः संवरन्ति ब्रह्मः असि सूर्यबलादित्यमः असि मास्ते शतो महिमा पश्यते धा देवमः असि वसोर्यस्रवसामः असि सुखादेवमः असि मन्ना देवानामसुतः पुरोहितो विभुज्योतिरनाभ्यं सायन्तैव सोर्धं विश्वेदिन्द्रशवक्षतं वसो निजाते जनमान ओजसा प्रतिभागं न देति या देवा उदिता सोर्धशनियकं रसः पिप्रेता निरवध्याता तं नो विद्रो वरुणो मामहन्तामदितेः सेन्दो पृथिवी उदयोः आकृष्णेन रजसा वर्तमानो निवेशयन्ममिदं मृत्याञ्चा हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन्ना हरे ओं भूर्भुवः स्वः नमस्ते रुद्रमन्यमौतोतैकवे नमः पालुभ्यमुतते नमः जातेर्दशिवा तनोरघोरा पापकाशिनी दयानस्तन्वा सन्तमया गिरिसन्ताभिजाकसे हे जामे त्वं गिरिसन्तहस्ते विगतवे शिवान् गिरिप्रदान् कुर्माहि वंशे कुरु
लोकं जगत शिवेन वचसा त्वा गिरिसाक्षात् वदामसि यथा नः सर्वं जगदश्वगुं सुमना असदाध्यवोचत विमुक्ता प्रथमो दैव्यो विगता एष सर्वाङ्गं वयं सर्वाश्रयातु धान्यो धराचे पराशुभा असौ ताम्रो अरुणौतपुत्रो सुमङ्गलः जय जैन गोमृगा अमितो दिशुलिकाः सहस्रशो वैकाकुण्ठेन असौ यो पशुपति नीलग्रीवो विलोहितः उग्रैनं गोपा अदृशन्नुतः सदिशो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मे अतो ते अस्य स्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तु वयोराज्ञोऽजन्मोदश्च ते हस्तैकवः पराता भगवो भव विद्यन्धनो कपतिनो विशल्यो वाणवाः अनेशं यस्य रायिकवः पुरुषलिकं गरे याते हेतिर्मे रुष्टमस्ते बभूवते धनो तयास्मान् विश्वस्तमैक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् गणतपिस्वतः अतो दैवविश्ववारे अस्मन् निधेहितम् अवदत्यधनुष्वर्गं सहस्रांश शते कुले निषेध्य शल्यानामुखा शिवो नः सुमनः भव नमस्तायुधाय नाथाय विष्णवे उभाभ्यामुखते नमो बाहुभ्यां तव धन्वने मानो महान्तं तमानो रगणमानो चन्दं तमानो शिवं मानो पदेः विदरं मोदमातरं मानः यस्तन्वोर्धरेका मानसोके तनये मानायुक्तिमानो गोकुमानो श्वेपुरेरिका मानो वीरानुग्रभाविनो पदेरे हनुमन्तः सवित्वा हवामहे नमो हिरण्यवाहवे सेनानेति शान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः समेन्द्राय त्रिकेमते मधेनां पतये नमो नमो हरिकेशाय पवित्रिणे पुष्टानां पतये नमो नमो बभुषाय व्याधिने नानां पतये नमो नमो भवशहेत्यै जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः श्रोताय देवनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वायुष्याय लोकदीनां पतये नमो नमो मन्त्रिणे वाणिगाय वृक्षाणां पतये नमो नमो जयघोघाय ग्रन्थयते पतीनां पतये नमो नमः कृष्णाय त्वया धावते सुतनां पतये नमो नमः सहमानाय व्याधिनाभ्याधिनीनां पतये नमो नमो निकङ्गिणे ककुभायस्तेनानां पतये नमो नमो निषेधवे परिचराय कन्यानां पतये नमो नमो पञ्चले परिमण्डले कायोनां पतये नमो नमो निकङ्गिनै कुलिमते दुष्कराणां पतये नमो नमः स्निग्धाभ्यो दीर्घाकुशभ्यो पुष्कतां पतये नमो नमो शिवभ्यो नक्तञ्चर्भ्यो विकन्तानां पतये नमः नमो श्रीगिरे गिरिचराय कुलञ्चानां पतये नमो नमः कुमभ्यो धन्वाय विष्णवो नमो नमः तन्वानेभ्यः प्रतिदलाने विष्णवो नमो नमः विष्णवो नमो नमो विष्णुभ्यो विष्णवो नमो नमः स्वभ्यो विष्णवो नमो नमः शयानेभ्यः सीने विष्णवो नमो नमः शिशभ्यो धाम विष्णवो नमो नमः शवाभ्यः शवापति विष्णवो नमो नमो स्वेभ्यो स्वपति विष्णवो नमो नमः आभ्याधिनेभ्यो विजयन्ते विष्णवो नमो नमो गणापति विष्णवो नमो नमो गणेभ्यो गणपति विष्णवो नमो नमो भ्रातेभ्यो भ्रातपति विष्णवो नमो नमो दशेभ्यो दशपति विष्णवो नमो नमो विरूपेभ्यो विश्वरूपे विष्णवो नमो नमः सेनाभ्यः सेनानि विष्णवो नमो नमो रथिभ्यो रथे विष्णवो नमो नमः
इहावेभ्यः पुण्डिशेभ्यो नमो नमः स्वयो मेभ्यो नमो नमः श्रियः स्वपतिभ्यो नमो नमो भवाय चन्द्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपतिने च वृत्तकेशाय च नमः सहस्राक्षाय च समधन्वने च नमो गिरिशयाय च शिबिविष्टाय च नमो मेभृष्टमाय च पुमते च नमो अश्वाय च वामनाय च नमो प्रियते च परिकीयसे च नमो वृद्धाय च समिधे च नमो ज्ञाय च प्रथमाय च नमः सवेकाधिकाय च नमः सेव्याय च नमो ऊर्म्याय च स्वन्याय च नमो नादेयाय च वीर्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिशताय च नमो जाम्याय च क्षेम्याय च नमः सौख्याय च प्रसन्याय च नमो पर्वत्याय च कल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेनाय च सुरथाय च नमः शूराय च भवेदिने च नमो भेल्मिने च कवचिने च नमो भार्मिने च परोदिने च नमः सुताय च सुरसेनाय च नमो द्वन्द्वयाय च अनन्याय च नमो विष्णवे च प्रवेशाय च नमो निकङ्गिने च कुदिमते च नमस्तेष्णे कवेटायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सूर्याय च प्रज्याय च नमः काट्याय च नेत्याय च नमः कोल्याय च सस्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च भृग्याय च नमो वेद्याय च तज्ञाय च नमो व्याध्याय च वैद्याय च नमो वात्याय च वैद्याय च नमो वात्याय च वासुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च वसुपतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्थाय च वार्याय च नमः प्रकरणाय च उत्तरणाय च नमः तेत्याय च कोल्याय च नमः शक्याय च पेन्याय च नमः शिव्याय च प्रवाज्याय च नमः किलोशिलाय च चरणाय च नमः कवटिने च पुरस्ताय च नमः हिरण्याय च प्रवध्याय च नमः प्रज्ञाय च गोष्ठ्याय च नमस्तव्याय च गेह्याय च नमो हृदयाय च निलेख्याय च नमः काट्याय च गवरेष्ठाय च नमः सुख्याय च हर्याय च नमः पापुष्याय च लस्याय च नमो लोप्याय चोल्प्याय च नमः ऊर्व्याय च शौर्व्याय च नमः पर्णाय च पर्णशलाय च नमः दूरमाणाय च विगते च नमः किलते च प्रकिलते च नमः इकुतगोधनकृतशवो नमो नमो महाकेभ्यो देवानां हृदयेभ्यो नमो विष्णुतेभ्यो नमो विष्णुतेभ्यो नमः ग्रापे अन्नस्पदे गर्जनीललोहिता आशां प्रजानां नेकां पशूनां माभेर्मारो मोचनः किञ्चन ममता हिमार्ग्राय तव शेतपतिने च धीराय गौरामहे मतिः गता समसतिपदे चतुपदे विश्वं पुष्टाङ्ग्रामे अस्मिन्ननातुरं माघातेर् शिवातनोः शिवं स्वाहा वेदे शिवार्दस्य वेदे कयानो वृणजीवसे परिणोर्दस्य हेतुगणतु पर्वे तस्य नोर्मदियघायो अवतिरामगवद्कर्पणे वस्तोकाय तनयाय वृणमे कृष्णमशिवो नः सुमना भवा परमे दृशायुधं निधाय कृतिं वसानाचर विनाकं विव्रतागहे विकीर्तविरोहित नमस्ते अस्तु भगवते हेतयं यमस्मन्निव पन्तुताः सहस्राणि सहस्रसोमाहोस्तव हेतयः तासामि सानो भगवः प्राचीनामुखाग्रते असङ्ख्याता सहस्राणि ते रुद्राः दिवोम्यामा एकागुसहस्रयोजने वधन्वा
भवादिते खागुंसयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रीकण्ठाः कुम्भ्रावसिताः ते खागुंसयोजने वधन्वानि तन्मसि नीलग्रीवाः श्रीकण्ठाः सर्वाद क्षमाचराः ते खागुंसयोजने वधन्वानि तन्मसि जय पुष्पिन्दरा नीलग्रीवा विरोहिताः ते खागुंसयोजने वधन्वानि तन्मसि ते भूतानामधिपतयो विशिखासः कपतिनः ते खागुंसयोजने वधन्वानि तन्मसि ते पदाम्पतिरक्षणेन वृद्धायुधुतः ते खागुंसयोजने वधन्वानि तन्मसि ते तीर्थानि प्रचलन्ति श्रीनाथानि खङ्गिनः ते खागुंसयोजने वधन्वानि तन्मसि ते कुर्वन्ति पात्रे कुपिवतो जनान् ते खागुंसयोजने वधन्वानि तन्मसि जय तावन्तश भूयानुशशिशोर्द्रावितस्तिरे ते खागुंसयोजने वधन्वानि तन्मसि नमोस्तुभ्यो जय दिविजय काम्बरिकमिकवः तेभ्यो तेभ्यो नमोऽस्तु तेनो बन्धु तेनो विजयन्तु जयन्ति कोदशनो जयशितमे काञ्चन वेदस्मः नमोऽस्तु तेभ्यो जय जय काम्बातैकवः तेभ्यो दशप्राचे दशदक्षिणा दशपते चेर्दशो दे चेर्दशोद्वाः तेभ्यो नमोऽस्तु तेनो बन्धु तेनो विजयन्तु जयन्ति कोदशनो जयशितमे काञ्चन वेदस्मः नमोऽस्तु तेभ्यो जय प्रजावन्तः सचेवहि एकमेरुग्रभागः शाश्वस्नान्विकयातम्युपस्वाहैकमेरुग्रभागः कुस्ते पशोः अवग्रमदेव चवदेवान्त्रम्बकम् यथानोपशिष्टर्यथानः श्रेयस्कर्यथानो व्यवसाययातभेकलमसि मेकलङ्गमेक्ष्वाय पुरुखाय मेकलम् सुखं मेकाय मेकैत्रम्बकं ददामहे सुगन्धिं पुष्टिवर्धनं भर्वारुकमिव वन्दनान् त्र्यम्बकं ददामहे सुगन्धिं प्रतिवेदनं भर्वारुकमिव वन्दनान् एतते रुद्रावसन्तेन परो मूल्यवतोतेः अवततधन्वा पिनाकावसः कृतिवासाय पुंसन्नः शिवोतिः त्रायुगञ्जवदनेः विश्वसुरायुगम्मादिदेवे सुरायुगन्धन्नोऽस्तु त्रायुगम्मा शिवो नामाश्वरिसेविका नमस्ते अस्तु मामाहि पुंसे निवर्तयाम्यायुगेनाध्यायुगजननाय रायस्पोकाय सुरदास्वाय सुवेद्याय हरि ओम मा उग्रश्च भीमश्च ध्वान्तश्च दुनिशासा शवाशा भीगवाच विशिवाः स्वाहा विनिगुं हृदयेन शनिगुं हृदयाग्रेण पशुबलेन कृष्णहृदयेन भवन्त्रिणाशवं मनसाभ्यामेशानं मञ्जुना महादेवमन्ता परिषदेनो ग्रन्थेवं परिष्टुना वसिष्ठानो तेनिवेदिकोऽस्याभ्यां मा उग्रन्लोहितेन मित्रघोषो प्रियेण दुरन्तो प्रियेण बलेन साध्यां प्रमुदा भवस्य कण्यको रुद्रस्यान्ता पार्श्वे महादेव श्रीर्चक्षुषे परुषो पशुपतेः पुरीतः हरि ओम मा भूर्भुवः स्वाहा पादशमे प्रशवशमे प्रयतिशमे प्रसिद्धिशमे धीर्षमे चतुष्षमे स्वरशमे श्लोकशमे स्वरशमे ज्योतिषमे ज्योतिषमे सुषमे दिनेन कुर्वन्तां मा प्राणशमे पानशमे ध्यानशमे सुषमे चिदञ्चमा कंचमे वाचमे मनशमे चक्षुषमे श्लोकंचमे रक्षसमे पलंचमे ज्ञान गवंताम ओजसमे साचमे आत्माचमे तरोषमे शर्मचमे वर्मचमे गानिचमे श्रेणिचमे परोगुभिचमे शरीराणिचमे आयुषमे जराचमे ज्ञान गवंताम यक्षंचमादिप्रियंचमे मनुष्यमे भावशमे वशमे वशमे देवाचमे महिमाचमे परिमाचमे प्रतिमाचमे महिमाचमे रागिमाचमे वृद्धंचमे वृक्षमे ज्ञान गवंताम श्रियंचमे सदाचमे जगचमे धनंचमे
क्रिया च मे मोदश्च मे जातं च मे जनित्यमानं च मे शोक्तं च मे सुकृतं च मे धृतेन कृतं ऋतं च मे कृतं च मे स्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमितं च मे भयं च मे सुखं च मे शयनं च मे शोकाश्च मे सुदिनं च मे धृतेन कृतं गन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे माश्च मे समृ च मे ज्ञातं च मे शोश्च मे प्रशोश्च मे स्थिरं च मे लयश्च मे धृतेन कृतं च मे महेश्च मे प्रियं च मे रुकामश्च मे कामश्च मे सौमनश्च मे भवश्च मे त्रैणं च मे भद्रं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे धृतेन कृतं कोट्च मे शून्यता च मे भयश्च मे रसश्च मे घृतं च मे मधु च मे सखिश्च मे सपेतिश्च मे गृहिश्च मे रुचिश्च मे चैत्रं च महोदयं च मे धृतेन कृतं रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विदुः च मे प्रभुः च मे पूर्णं च मे पूर्णतरं च मे पूयवं च मे चित्तं च मे नं च मे शुच मे धृतेन कृतं वित्तं च मे वेद्यं च मे भूतं च मे भव्यं च मे शुभ्रं च मे शुभ्रियं च मलिद्धं च मलिद्दिश्च मे कीर्तं च मे कीर्तिश्च मे मतिश्च मे सुमतिश्च मे धृतेन कृतं वीर्यश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मृगाश्च मे कल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे मेवाराश्च मे गोधूमाश्च मे मसूराश्च मे धृतेन कृतं अस्माच्च मे मृत्तिका च मे गिरश्च मे पर्वताश्च मे शिखराश्च वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शेषं च मे प्रभु च मे धृतेन कृतं हरिश्च महावश्च मे देवश्च मोहरश्च मे कृतव्याश्च मे कृतव्याश्च मे रम्याश्च मे पशवारण्याश्च मे वितं च मे विदिश्च मे भूतं च मे भूतिश्च मे धृतेन कृतं वसु च मे वसतिश्च मे कर्म च मे सृष्टिश्च मे तच्च महेनुश्च मे क्रिया च मे गतिश्च मे धृतेन कृतं हरिश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पूर्वा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे धृतेन कृतं मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे दाता च महेन्द्रश्च मे पृष्ठा च महेन्द्रश्च मे मरुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे धृतेन कृतं पृथिवी च महेन्द्रश्च मे तर्जं च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे समाश्च महेन्द्रश्च मे नक्षत्राणि च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे धृतेन कृतं अघोषश्च मे रश्मिश्च मे लाभ्यश्च मे विपतिश्च मौपाकुश्च मे तत्रावश्च महेन्द्रवायवश्च मे मैत्रावर्गश्च अश्विनश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मन्दे च मे धृतेन कृतं आग्नेयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च महेन्द्राण्यश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्मीवतश्च मे हारियोजनश्च मे धृतेन कृतं सुजश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे रावाणश्च मे दिगमणे च मे पूतवृच महाधवनीयश्च मे वेदिश्च मे परैश्च मे भगदश्च मे स्वगाकारश्च मे धृतेन कृतं अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे बुधयः सकलयोदिश्च मे धृतेन कृतं व्यतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे पूर्वशीर्षेण मे धृतेन कृतं एका च मे त्रिशश्च मे त्रिशश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे
पंचविंशतिश्चमे सप्तविंशतिश्चमे सप्तविंशतिश्चमे नवविंशतिश्चमे नवविंशतिश्चमे एकत्रिंशतिश्चमे एकत्रिंशतिश्चमे त्रयस्त्रिंशतिश्चमे दिनेन भवन्ताम् ततसश्चमे चौचमे चौचमे द्वादशचमे द्वादशचमे षोडशचमे षोडशचमे विंशतिश्चमे विंशतिश्चमे चतुर्विंशतिश्चमे चतुर्विंशतिश्चमे षड्विंशतिश्चमे षड्विंशतिश्चमे द्वात्रिंशतिश्चमे द्वात्रिंशतिश्चमे षट्त्रिंशतिश्चमे षट्त्रिंशतिश्चमे चत्वारिंशतिश्चमे चत्वारिंशतिश्चमे चतुश्चत्वारिंशतिश्चमे चतुश्चत्वारिंशतिश्चमे षट्चत्वारिंशतिश्चमे दिनेन कल्पन्ताम् त्रयश्चमे त्रयश्चमे द्वितीयवार्षमे द्वितीयोहिचमे पञ्चाविश्चमे पञ्चाविश्चमे त्रिवशश्चमे त्रिवशाचमे तृतीयवार्षमे तृतीयोहिचमे दिनेन कल्पन्ताम् षष्ठवार्षमे षष्ठोहिचमवशाचमे वशाचमैकवशमे भेयशमे नृवाशमे धेनुश्चमे दिनेन कल्पन्ताम् वाहनाय स्वाहा प्रशवाय स्वाहा प्रियाय स्वाहा कृतवे स्वाहा वशवे स्वाहा प्रभवे स्वाहा मेमुग्धाय स्वाहा मुग्धाय वैनकोशिनाय स्वाहा वैनकोशिनान्त्यायनाय स्वाहा ध्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते रान्वित्राय यन्तासि जमनवोर्गे त्वा विषयित्वा प्रदानान् पारिमयाय आयुर्जनेन कृपतां प्राणोजनेन कृपतां चक्षुर्जनेन कृपतां स्तोत्रञ्जनेन कृपतां वाग्जनेन कृपतां मनोजनेन कृपतां आत्माजनेन कृपतां ब्रह्माजनेन कृपतां ज्योतिर्जनेन कृपतां कुशलजनेन कृपतां कृष्णजनेन कृपतां जनोजनेन कृपतां सोमश्चरक्षसामचमेचरधन्तरञ्च सदेवा अगन्मावृता अभूमप्रजापतेः प्रजा अभूमवे स्वाहा हरिः ॐ मारिचं वाचं प्रपद्ये मनोजयो प्रपद्ये सामप्राणं प्रपद्ये चक्षो श्रोत्रं प्रपद्ये पालोजः सहोजो मयि प्राणापानौ जन्मे चित्रां चक्षुगो मनसो वादित्रणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवस्य स्वस्तिः भूर्भुवः स्वः भुवदोति सदा वृथः शकाकया सतिष्ठया वृथा कृपासत्यो वदानामगुं हृष्टो मत्सरन्दसः क्रीडाचिदारुजे पशो अभिपुनः सखीनामविता चरित्रिणां कथं भवास्योतिभिः कया त्वन्नोत्याभिप्रमन्दसे बृहन् कया स्तोत्रिभ्यावर इन्द्रो विश्वराजति सन्नो अस्तुतिपदे सञ्चतुपदे सन्नो विक्रः संवरुणः सन्नो भवतु जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतार्कुशन्न सवतु सूर्यः सन्नः कणिकदेवः भजन्यो अभिवर्गतो अहनिशं भवन्तु नः शकुं रात्रिः प्रतिहीयतां सन्न इन्द्राग्नि भवतामहोभिः सन्न इन्द्र वरुणारात्रय सन्न इन्द्र भूगण वाजसातौ समिन्द्र सोमा सुविताय सञ्जोः सन्नो देवीरविषयापो भवन्तु प्रीतये सञ्जोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षराणि वेशरि दर्शानः शर्मसुप्रथाः आपोहिष्ठामयो भुवस्थानभूजे तदातनामहेरणाय चिकसेतो वः शिवतमो रसस्य वाजयते हनः उसतीरिव मातरः तस्मारङ्गमामवोज शिक्षया यदिन्वथा आपोजनेताचनः द्योः शान्तिरन्तर्जगो शान्तिः पृथिवी शान्तिरापः शान्तिरोकरयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति त्रिते त्रिगुं नमामि दृश्यमा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मामि दृश्यः चक्षुषा सर्वाणि भूतानि समीक्षे दृश्यः चक्षुषा समीक्षामहे त्रिते
शान्ति शान्ति शान्ति
शरण्यासः ॐ मनो ज्योतिर्युगमादस्य वैश्वविन्दनिमन्तनो परिषञ्जनको समिमन्तरातो विश्वे देवाः संयमादयन्तामो प्रतिष्ठाभ्याय नमः ॐ अवोदिनीः समिधा जनानां प्रतिधेनु विवायति मुखा सम्मार्जवादिमरमयामुधियानाः प्रवानवः स्रतेनागमक्षं शिरसि स्वाहा ॐ मोढानन्दियो अरतिं प्रहिया वैश्वानरमृताय कमलीं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः भौतिकाय वदना ॐ मर्माणि देवर्मणा च दयामि सोमस्वराजमितेनानुसाम गर्भरीयो वरुणस्य गृणोतु जयन्तन्त्वानुदेवा वदन्तो कवचाय ॐ विश्वतचक्षुरुत विश्वतो मुख विश्वतो बाहुरुत विश्वस्तात् सम्बाहुयान्तमदिशं पदत्रेभ्या वा भूमि जनयन् देवैका नित्रताय वोषा ॐ मानसोकेतने मानालिकानो गोपुमानो स्वेपुरीरिका मानो वीराद्रभामिनो परीरहवित्वं सरविद्वा ध्यानम् ॐ जटाटवीगलज्वल प्रवाहपाविलस्तरे जलेवलं वलम्बिताम्बुजङ्गतुङ्गमालिका डमड्डमड्डमड्डमन्निनादवड्डमरवयं जटाविशङ्गताण्डवं तनोतु नः शिवः जटाकटाः सम्भ्रमं भ्रमन्निधिं फणिर्झरि विलोलवीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगद्गलल्ललाटपट्टपावनि किशोरचन्द्रशेखरे रतिर्गतिक्षणं मम किशोरचन्द्रशेखरे रतिर्गतिक्षणं मम ॐ कालहर कष्टहर दुःखहर दारिद्र्यहर सर्वपापहर सर्वसङ्कष्टहर हर हर महादेव अनोत्तरपूजनम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारं ममलेश्वरं परल्यां वैद्यनाथं च यागिन्यां भीमशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यां विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं भूष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातःपरे नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति सप्तजन्मकृतं पापं स्मरणेन विनश्यति भूर्भुवस्सुवः भगवते साम्ब सदाशिवाय नमः धूपदीपनैवेद्यपुङ्गिफलताम्बूलसहित तद्विदक्षिणां समर्पयामि प्रार्थयेता ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म
जानामि कीदृशो श्रीमहेश्वर यादृशो श्रीमहादेव तादृशाय नमो नमः। बोले शंकर भगवान की जय।
जलेन शीतलीकरणं पुष्पैरेवादिवन्दनम् आरोग्यार्थे आत्मादिवन्दनम् आरोग्यार्थे देवादिवन्दनम् हस्तो प्रक्षाल्यः मंत्रपुष्पांजलि ओम यथेन अर्चनाय
सत्य सनातन धर्म की